बालकृसुन्दरीदेवी अष्टोत्तरशतमः ॐ कल्याण्यै नमः ॐ त्रिपुरायै नमः ॐ बालायै नमः ॐ मायायै नमः ॐ त्रिपुरसुन्दर्यै नमः ॐ सुन्दर्यै नमः ॐ सौभाग्यवत्यै नमः ॐ क्लीङ्कार्यै नमः ॐ सर्वमङ्गलायै नमः ॐ ह्रीङ्कार्यै नमः ॐ स्कन्दजनन्यै नमः ॐ परायै नमः ॐ पञ्चदशाक्षर्यै नमः ॐ त्रिलोक्यै नमः ॐ मोहनायै नमः ॐ अधिशाय नमः ॐ सर्वेश्वै नमः ॐ सर्वरूपिण्यै नमः ॐ सर्वसंक्षोभिन्यै नमः ॐ पूर्णायै नमः ॐ नवमुद्रेश्वर्यै नमः ॐ शिवायै नमः ॐ अनङ्गकुसुमायै नमः ॐ ख्यातायै नमः ॐ अनङ्गभुवनेश्वर्यै नमः ॐ जप्यायै नमः ॐ स्तव्यायै नमः ॐ श्रुत्यै नमः ॐ नित्यायै नमः ॐ नित्यक्लिन्नायै नमः ॐ अमृतोद्भवायै नमः ॐ मोहिन्यै नमः ॐ परमायै नमः ॐ आनन्दायै नमः ॐ कामेश्यै नमः ॐ तरुण्यै नमः ॐ कलायै नमः ॐ कलावत्यै नमः ॐ भगवत्यै नमः ॐ पद्मरागकिरीटिन्यै नमः ॐ सौगन्धिन्यै नमः ॐ सरिद्वेन्यै नमः ॐ मन्त्रिन्यै नमः ॐ मन्त्ररूपिण्यै नमः ॐ तत्त्वत्रयै नमः ॐ तत्त्वमयै नमः ॐ सिद्धायै नमः ॐ त्रिपुरवासिन्यै नमः ॐ श्रियै नमः ॐ मत्यै नमः ॐ महादेव्यै नमः ॐ कौलिन्यै नमः ॐ परदेवतायै नमः ॐ कैवल्यरेखायै नमः ॐ वशिन्यै नमः ॐ सर्वेश्यै नमः ॐ सर्वमातृकायै नमः ॐ विष्णुस्वस्रे नमः ॐ देवमात्रे नमः ॐ सर्वसम्पत्पधायिन्यै नमः ॐ आधारायै नमः ॐ हितपत्निकायै नमः ॐ स्वादिष्टानसमाश्रयायै नमः ॐ आज्ञायै नमः ॐ पद्मासनासीनायै नमः ॐ विशुद्धस्थलसंस्थितायै नमः ॐ अष्टत्रिंशत्कलामूर्त्यै नमः ॐ सुषुज्ञायै नमः ॐ चारुमध्यमायै नमः ॐ योगीश्वर्यै नमः ॐ मुनिध्येयाय नमः ॐ परब्रह्मस्वरूपिण्यै नमः ॐ चतुर्भुजायै नमः ॐ चन्द्रचूडायै नमः ॐ पुराण्यै नमः ॐ आगमरूपिण्यै नमः ॐकाराधयै नमः ॐ महाविद्यायै नमः ॐ महाप्रणवरूपिण्यै नमः ॐ भूतेश्वर्यै नमः ॐ भूतमयै नमः ॐ पञ्चाशत्वर्णरूपिण्यै नमः ॐ षोडान्यासमहाभूषायै नमः ॐ कामाक्यै नमः ॐ दशमातृकायै नमः ॐ आदारशक्यै नमः ॐ अरुणायै नमः ॐ लक्ष्म्यै नमः ॐ श्रीपुरभैरव्यै नमः ॐ त्रिकोणमध्यनिलयायै नमः ॐ षट्कोणपुरवासिन्यै नमः ॐ नवकोनपुरावासायै नमः ॐ बिन्दुस्थलसमन्वितायै नमः ॐ अघोरायै नमः ॐ मन्त्रितपदायै नमः ॐ वामिन्यै नमः ॐ भवरूपिण्यै नमः ॐ एतस्यै नमः ॐ सङ्कर्षिन्यै नमः ॐ दात्यै नमः ॐ उमायै नमः ॐ कात्यायन्यै नमः ॐ शिवायै नमः ॐ सुलभायै नमः ॐ दुर्लभायै नमः ॐ शास्त्यै नमः ॐ महाशास्त्यै नमः ॐ शिखण्डिन्यै नमः इति सम्पूर्णम्